स्थापयामि ओम तारकेश्वराय नमः स्थापयामि ओम मातृभैरवाय नमः स्थापयामि ओम भैरवाय नमः स्थापयामि सिद्धार्थ भैरवाय नमः स्थापयामि ओम सिद्धार्थ भैरवाय नमः स्थापयामि ओम सहार भैरवाय नमः स्थापयामि ओम भैरवाय नमः स्थापयामि ओम नाना भैरवाय नमः स्थापयामि नाना भैरवाय नमः स्थापयामि ओम भैरवाय नमः स्थापयामि ओम सिद्धार्थ भैरवाय नमः स्थापयामि ओम प्रतिष्ठा सर्वजीवानां मित्रावताय ग्रहमंडल देवता सह ओम भर्वस्वसु प्रतिष्ठा वरदो भवतः बोले भगवती जगदंबिका नवदुर्गा श्री मेरड़ी माता की जय। અહીંયા રાવણામાં બેઠેલા મોટા મોટા વડીલો હોય જમવાનું ચાલુ થઈ ગયું છે તો પ્રસાદ માટે વધારે હવે આપણે લોબીલા ના થાય તે માટે જેમ બને તેમ પ્રસાદ શરૂઆત કરો ભાઈ। અહીંયા માતાજીનો પ્રસાદ ધરાઈ દીધો છે, પ્રસાદ ચાલુ છે ભાઈ, લાઈનમાં જોડાઈ જાઓ। नमस्कार कर दो हरि ओम ओम नमः संभवाय च मयो भवाय च नमः शंकराय च मिश्राय च नमः शिवाय च शिवतराय च ओम मृत्युंजय महादेव त्राहि मां शरणं गत जन्म मृत्यो जराव्याधि पीडित कर्म बंधने। भगवान महादेव जी ने नमस्कार करिए अपना ओम वंदे हरि ओम वंदे देवी उमापति सुरगुरु वंदे।